यज्ञम् पशूनुपपति योऽग्निमुद्वासयते पञ्चकपालः पुरोडासो भवति पान्तो यज्ञः पान्ता पशवो यज्ञमेव पशूनवरुन्धे वीरः वागेश देवानां योऽग्निमुद्वासयते न वागेतस्य ब्राह्मणार्ताय पुरान्नमक्षन् पङ्क्यो याज्यानुवाक्या भवन्ति पान्तो यज्ञः पान्तः पुरुषो देवानेव वीरन्यरपदायाग्निम् पुनराधत्ते शताक्षरा भवन्ति शतायः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति यद्वाग्निराहितो नर्ध्यते ज्यायो भागते यन्निकामयमानो यदाग्नेयकम् सर्वम् भवति सैवास्यर्ध्यः संवायेतस्य गृहे वाक्सृज्यते योऽग्निमुद्वासयते सवाचकम् सकम् दृष्टान् निजमानयेश्वरो न परा भवितोर्विभक्तयो भवन्ति वाचो विधृत्ते यजमानस्यापरा भावाय विभक्तिम् करोति ब्रह्मैव तदकरुपानुष्वेर्यथा वामम् वसुविविधानो गुहरितादृगेव तदग्निम् प्रतिष्ठगतन्निराह यथा वामम् वसुविविधानो प्रकाशम् जिगमिषरितादृगेव विभक्तिमुक्त्वा प्रयाजेन वषट्करोत्यायतनादेव नैति यजमानो वै पुरोडाशः पशवनेते आहुतीयदपितः पुरोडाशमेते आहुति जुहोति यजमानमेवोभयतः पशुभिः परिगृह्णाति